नमस्ते everyone. अथ योगमनोविज्ञानदर्शनम् पतञ्जलयोगसूत्रपाठः समाधिपादः अथ प्रथमोऽध्यायः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपे वस्थानम् वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्यया विकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना तमोरुत्तिर्निद्रा अनुभूतविषया सम्प्रमोष्य स्मृतिः अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कार सेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दास्मितारूप अनुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारः शेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धा वीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् तीव्रसंवेगानामासन्नः मृदुमध्यादिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकशयैरपरं दृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् स पूर्वेषामपि गुरुकालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनादिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्या विरतिभ्रान्तिदर्शनालब्धभूमिकत्वा नवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासविक्षेपसह भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्रीकरुणमुदितोपेक्षाणां सुखदुःखपुण्यपुण्याविषयाणां मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां प्रच्चर्धनविधारणाभ्यां वा प्राणस्य विषयवति वा प्रवृत्तिरुत्पन्नमनसस्थितिनिबन्धिनी विशोका वा ज्योतिष्मते वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानालम्बनौ वा यथाभिमतध्यानाद्वा परमाणु परममहत्त्वान्तोऽस्य वशीकारः क्षीणरुत्तैरभिजातस्येव मणेर्ग्रहितृग्रहणग्राहेषु तत्तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्ये वार्तमात्र निर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् ता एव स बीजः समाधिः निर्विचारवैशारध्येद्यात्मप्रसादः ऋतम्बरतत्त्वप्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषयविशेषर्तत्वात् तज्जः संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधा निर्वेजः समाधिः इति प्रथमोऽध्यायः
समाधिपादः योगेन चित्तस्य पदेन वाचं मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि. Namaste everyone.